संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हम चतुर्थी विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी चतुर्थी विभक्ति के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं चतुर्थी विभक्ति प्रयोगान् पठितवन्तः। यथा देवाय नमः, माता बालकाय दुग्धं ददाति, शीला मीनायै ईर्ष्यति, सः भानवे नमः इति वदति। एवं बहूनि वाक्यानि वयं पठितवन्तः। इदानीं चतुर्थी विभक्तेः एकं नूतनम् अंशं पठामः। यथा मयङ्कः पार्थाय द्विचक्रिकाम् आनीतवान्। मयङ्कः पार्थाय द्विचक्रिकाम् आनीतवान्। वदन्तु। मयङ्कः पार्थाय द्विचक्रिकाम् आनीतवान्। राजेशः खुशाल्यै क्रीडनकम् आनयति। राजेशः कुशाल्यै क्रीडनकम् आनयति। पिता पुत्रीभ्यः पुस्तकानि आनीतवान्। अनन्तः जामात्रे गतिम् आनीतवान्। मयङ्कः कस्मै द्विचक्रिकाम् आनीतवान्? मयङ्कः पार्थाय द्विचक्रिकाम् आनीतवान्। उत्तमम्। राजेशः कस्यै क्रीडनकम् आनयति? राजेशः कुशाल्यै क्रीडनकम् आनयति। पिता काभ्यः पुस्तकानि आनीतवान्? पिता पुत्रीभ्यः पुस्तकानि आनीतवान्। अनन्तः कस्मै घटिम् आनीतवान्? अनन्तः जामात्रे गतिम् आनीतवान्। उत्तमम्। पार्थाय, खुशाल्यै, पुत्रीभ्यः, जामात्रे एतानि चतुर्थी विभक्ति रूपाणि सन्ति। कः कस्मै किम् आनयति? यथा मयङ्कः पार्थाय द्विचक्रिकाम् आनीतवान्, अर्थात् मयङ्कः पार्थस्य कृते आनीतवान्। यस्मै आनयति तस्य चतुर्थी विभक्ति भवति। यथा जामात्रे घटिम् आनीतवान्। जामाता अस्ति खलु, तस्य कृते घटिम् आनीतवान्। अतः जामाता इति शब्दः अस्ति, तत्र चतुर्थी विभक्तिः भवति। आनयति तदर्थम् आनयति, अतः तादर्थे चतुर्थी विभक्तिः भवति। जामात्रे आनयति, पुत्रीभ्यः आनयति, खुशाल्यै आनयति, क्रीणाति। यथा माता पुत्र्यै वनितास्यूतं क्रीणाति। भगिनी अनुजाय पुस्तकं क्रीणाति। दोहित्रः मातामह्यै शाटिकां क्रीणाति। क्रीणाति, आनयति, स्वीकरोति,
इति यदा भवति तदा चतुर्थी विभक्तिः भवति। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्ति वा? अस्तु, वदामः। उत्तमम्। भवान् वदतु। अहं मित्राय पुस्तकानि आनीतवान्। माता पुत्रेभ्यः फलानि आनीतवती। अहं रामाय वस्त्राणि आनीतवान्। समीचीनम्। अहं पित्राय अङ्कनीम् आनयामि। अहं पित्रे अङ्कनीम् आनयामि। पुनः वदतु। अहं पित्रे अङ्कनीम् आनयामि। रमेशः मात्रे घटीम् आनीतवान्। योगेशः पत्न्यै शाटिकाम् आनीतवान्। राकेशः अनुजाय दूरदर्शनं क्रीणाति। चिकित्सकः रुग्णेभ्यः औषधम् आनयति। सः महेशाय युतकं क्रीणाति। भवती वदतु। पिता पुत्राय लेखनीम् आनयति। चिकित्सकः रुग्णाय औषधम् आनयति। आपणिकः गृहस्थाय तण्डुलम् आनयति। सञ्जना मानसायै घटीम् आनयति। शिक्षकः छात्राय पुस्तकम् आनयति। माता पुत्रेभ्यः कङ्कणानि आनयति। माता पुत्राय पाञ्चालिकाम् आनयति। पिता पुत्राय स्कूटर यानम् आनयति। स्कूटर यानम् आनयति। पुनः वदतु। पिता पुत्राय स्कूटर यानम् आनयति। मम पिता मह्यम् उपनेत्रम् आनीतवान्। आनयति, क्रीणाति इति प्रयोगे चतुर्थी विभक्ति ज्ञातवन्तः। इदानीम् एकं नूतनम् अंशं जानीमः। अत्र कोऽपि व्यायामं करोति वा? ओ, उत्तमम्। व्यायामः आरोग्याय कल्पते। आरोग्याय व्यायामः कल्पते। ध्यानं करोति कोऽपि? ध्यानम् अहं करोमि। ओ, उत्तमम्। ध्यानम् एकाग्रतायै कल्पते। पुस्तकं ज्ञानाय कल्पते। वृक्षः तापनिवारणाय कल्पते। कल्पते इति शब्दः यदा भवति तदा चतुर्थी विभक्तिः भवति। कल्पते यदा कल्पते इति प्रयोगः भवति तदा चतुर्थी विभक्तिः भवति। कल्पते इति प्रयोगं कृत्वा भवन्तः वाक्यानि वदन्ति वा? भवान् वदतु। संस्कृतभाषा राष्ट्रैक्याय कल्पते। प्रातः शीघ्रम् उत्थानम् आरोग्याय कल्पते। आलस्यं नाशाय कल्पते। दुर्व्यसनं सुखाय न कल्पते। भक्तिः मोक्षाय कल्पते। मोक्षाय कल्पते। मोक्षाय कल्पते। पुनः वदतु। भक्तिः मोक्षाय कल्पते। उत्तमः उपायः तृप्त्यै कल्पते। प्रियवचनं कस्य सन्तोषाय न कल्पते। उत्तमम्। गुरुणाम् उपदेशः हिताय कल्पते। धनं लोभाय कल्पते। भवती वदतु। युद्धं सुखाय न कल्पते। वेगेन वाहनचालनम् अपघाताय कल्पते। कोलाहलः शिरोवेदनाय कल्पते। कोलाहलः शिरोवेदनायै कल्पते। दुष्टस्य विद्या विवादाय कल्पते। अलङ्कारः सौन्दर्याय कल्पते। परिश्रमः सफलतायै कल्पते। सफलतायै कल्पते। परिश्रमः सफलतायै कल्पते। अब आप जान गए होंगे कि जब कल्पते इस क्रियापद का प्रयोग किया जाता है तब भी चतुर्थी विभक्ति का प्रयोग होता है। जैसे
पुस्तकं ज्ञानाय कल्पते। संस्कृत भाषा राष्ट्रैक्याय कल्पते। वृक्षः ताप निवारणाय कल्पते। भक्तिः मोक्षाय कल्पते। युवकः भानवे अर्घ्यं समर्पयति। पिता पुत्राय चित्रं दर्शयति। समर्पयति दर्शयति इत्यनयोः प्रयोगे अपि यस्मै दर्शयति यस्मै समर्पयति तस्य चतुर्थी विभक्तिः भवति। भामाशा प्रतापाय धनं समर्पयति। प्रतापः स्वमातृभूम्यै जीवनं समर्पयति। युवकः देशाय स्वकौशल्यं समर्पयति। माता पुत्र्यै शाटिकां दर्शयति। मेघा सख्यै पुस्तकं दर्शयति। युवकः मित्राय चित्रं दर्शयति। समर्पयति दर्शयति एतयोः अभ्यासं कुर्मः। माता सख्यै गृहं दर्शयति। शिक्षकः छात्राय प्रदर्शनीं दर्शयति। अहं वदामि अनन्तरं सर्वे वदन्तु। माता सख्यै गृहं दर्शयति। माता सख्यै गृहं दर्शयति। पठन्तु। शिक्षकः छात्राय प्रदर्शनीं दर्शयति। युवकः पित्रे स्वधनं समर्पयति। योगिनां साधवे फलानि समर्पयति। अत्र सख्यै छात्राय पित्रे साधवे यस्मै समर्पयति तस्य चतुर्थी विभक्तिः अस्ति। सः दर्शयति। कस्मै दर्शयति? अहं शब्दं वदामि, भवन्तः पूर्णं वाक्यं वदन्तु। यथा सः रमेशः चित्रं। सः रमेशाय चित्रं दर्शयति। अवगतं? रमेशः चित्रं, सः रमेशाय चित्रं दर्शयति। राधाकृष्णः स्वगृहं। सः राधाकृष्णाय स्वगृहं दर्शयति। मुकुन्दः कार्यालयः। सः मुकुन्दाय कार्यालयं दर्शयति। कार्यालयं दर्शयति। पुनः वदन्तु। सः मुकुन्दाय कार्यालयं दर्शयति। अनुजा शाटिका। सः अनुजायै शाटिका दर्शयति। शाटिकां दर्शयति। पुनः वदन्तु। सः
अनुजायै शाटिकां दर्शयति। मित्रम् आभूषणम् सः मित्राय आभूषणं दर्शयति। सखी नाटकम् सः सख्यै नाटकं दर्शयति। भगिनी गृहम् सः भगिन्यै गृहं दर्शयति। दर्शयति समर्पयति यस्मै दर्शयति यस्मै समर्पयति तस्य चतुर्थी विभक्तिः भवति। समर्पयति, दर्शयति इन क्रियापदों के प्रयोग में भी जिसे समर्पण किया जाता है या जिसको दिखाया जाता है उसके लिए चतुर्थी विभक्ति का प्रयोग होता है। वयम् इदानीम् एकं सुभाषितं शृणुमः। विद्वानेव विजानाति विद्वज्जन परिश्रमम् न हि वन्द्या विजानाति गुरुं प्रसव वेदना। विद्वानेव विजानाति विद्वज्जन परिश्रमम् न हि वन्द्या विजानाति गुरुं प्रसव वेदना। न हि वन्द्या विजानाति गुरुं प्रसव वेदना। सुभाषितकारः वदति विद्वान एव विजानाति विद्वज्जन परिश्रमम्, अर्थात यह परिश्रमं करोति सः एव परिश्रमस्य मूल्यं जानाति। यह कार्यं करोति सः एव परिश्रमपूर्वकं कार्यं साधयति। यदा सः कार्यार्थं परिश्रमं करोति तदा तत्र कति कष्टानि भवन्ति, अवरोधाः भवन्ति, तत्सर्वं सः जानाति। किन्तु एकः जनः अन्यस्य दोषान् पश्यति, केवलम् उपदेशं करोति, निन्दां करोति, सः तस्य परिश्रमस्य विषये किं वा जानीयात्। यः परिश्रमपूर्वकं स्वकार्यं साधयति सः अन्यस्य कार्यस्य परिश्रमम् अपि अवगच्छति। एतत् दर्शयितुम् अत्र सुभाषितकारः एकम् उदाहरणं वदति। एका महिला या पुत्रं प्रसूतवती अस्ति सा एव प्रसव वेदनां जानाति। यस्याः अपत्यमेव नास्ति तादृशी वन्ध्या यावत् अपि प्रसव वेदनायाः विषये शृणोति सा तस्य अनुभूतिं कथं कर्तुं शक्नोति। अतः एव परिश्रमः इति स्वस्य एव चिन्तनस्य अनुभवस्य विषयः अस्ति। अतः अन्येषां परिश्रमः यदि ज्ञातव्यः तर्हि अस्माभिः अपि परिश्रमपूर्वकं कार्यं करणीयम्। यदि वयं कार्यं कुर्मः तर्हि वयम् अन्यस्य परिश्रमविषये जानीमः। अतः अत्र विद्वज्जनस्य परिश्रमः एकः विद्वान् एव विजानाति इति सुभाषितकारः सत्यमेव वदति। सुभाषित का अर्थ विद्वान लोग ही विद्वानों के परिश्रम को समझते हुए उनका आदर करते हैं। जिस प्रकार प्रसव वेदना की पीड़ा को वह स्त्री ही समझ सकती है जो स्वयं प्रसव वेदना का अनुभव कर चुकी है, बांझ महिला प्रसव वेदना की पीड़ा को कभी नहीं जान सकती है। अहम् इदानीम् एकां कथां कथयामि। सर्वे सावधानेन शृण्वन्तु। सुन्दरपुर नामकम् एकं राज्यम् आसीत्। तस्य राज्यस्य राजा माधवसेनः आसीत्। महाराजः माधवसेनः प्रजावत्सलः राजा आसीत्, जनप्रियः अपि। तस्मिन् राज्ये
कोऽपि उद्योगरहितः न आसीत्। गच्छता कालेन माधवसेनः वृद्धः भवति। स्वस्य वृद्धावस्थां ज्ञात्वा सः राज्यभारं ज्येष्ठपुत्राय ददाति। ज्येष्ठपुत्रः अभिनवसेनः अपि शूरः आसीत्। सः अपि उत्तमरीत्या प्रजाः पालयति। किन्तु अभिनवसेनः केषुचित् विषयेषु हठाग्रही आसीत्। एकः विषयः मनसि प्रविष्टः चेत् यावत्पर्यन्तं समाप्तं न भवति तावत्पर्यन्तं तं विषयं न त्यजति। एषः अभिनवसेनः तिन्त्रिणीप्रियः आसीत्। किन्तु तस्मिन् राज्ये सर्वत्र निम्बवृक्षाः आसन्। महाराजः अभिनवसेनः चिन्तयति यत् यदि समग्रे देशे तिन्त्रिणीवृक्षाः भवन्ति तर्हि उत्तमं भवेत्। सः मन्त्रिणः आहूय आदेशं कृतवान्, सर्वत्र निम्बवृक्षाः सन्ति, निम्बवृक्षाणां कर्तनं कृत्वा सर्वत्र तिन्त्रिणी सस्यानि स्थापयन्तु इति। मन्त्रिणः महाराजस्य आदेशं निवारयितुं बहु प्रयत्नं कृतवन्तः, किन्तु निष्फलाः एव। अनन्तरं महाराजस्य आदेशानुसारं निम्बवृक्षाणां कर्तनम् अभवत्। कतिचन वर्षाणि व्यतीतानि। तस्मिन् देशे जनाः रोगिणः भवन्ति। कुष्ठरोगः, चर्मरोगः इति रोगग्रस्ताः जनाः बहु पीडिताः भवन्ति। राज्यस्य वैद्याः रोगस्य कारणम् अन्वेष्टुं बहु प्रयत्नं कृतवन्तः, किन्तु मूलं हस्ते न आगतम् एव। कदाचित् महाराजः माधवसेनः स्वयं रोगपीडितः अभवत्। राज्यवैद्याः बहु औषधानि दत्तवन्तः, उपचारान् कृतवन्तः, तथापि रोगः न गच्छति एव। अनन्तरं समीपदेशात् एकः वैद्यः आहूतः। सः वैद्यः मन्त्रिभिः च सह चर्चां कृतवान्, महाराजेन सह वार्तालापं कृतवान्। सः रोगस्य मूलं ज्ञातवान्, किन्तु महाराज भयात् सः महाराजस्य पुरतः एतं विषयं न उक्तवान्। दैवयोगेन तस्मात् देशात् एकः जनः अन्यदेशं प्रति प्रवासार्थं गच्छति स्म। एषः वैद्यः तम् आहूय उक्तवान्, भवान् मम एकं वचनं शृणोतु इति। सः पृच्छति, किम्? वैद्यः वदति, भवान् यदा अन्यग्रामं गच्छति तदा गमनसमये यदा श्रान्तिः भवति तदा तिन्त्रिणीवृक्षस्य अधः एव विश्रामं करोतु, किन्तु प्रत्यागमनसमये निम्बवृक्षस्य अधः एव विश्रान्तिं स्वीकरोतु इति। सः यात्रिकः वैद्यस्य वचनम् अङ्गीकृतवान्। एकमास अनन्तरं यात्रिकः पुनः स्वराज्यं प्रति आगतवान्। वैद्यः तं प्रवासस्य अनुभवं पृष्टवान्। यात्रिकः उक्तवान्, गमनसमये अहं भवतः वचनानुसारं तिन्त्रिणीवृक्षस्य अधः एव विश्रामं कृतवान्। आगमनसमये निम्बवृक्षस्य अधः विश्रामं कृतवान्, किन्तु तत्र एकम् आश्चर्यम् अभवत्। गमनसमये अहं कुष्ठरोगेण पीडितः आसम्, किन्तु आगमनसमये मम कुष्ठरोगः स्वयमेव गतः इति आश्चर्यम् अभवत्। वैद्यः तं पथिकम् उक्तवान्, भवान् स्वस्य अनुभवं महाराजं वदतु इति। सः यात्रिकः महाराज समीपं गत्वा स्वस्य यात्रायाः विषये उक्तवान्। महाराजः निम्बवृक्षाणां महत्त्वं ज्ञातवान्।
अनन्तरं सः सर्वत्रापि निम्बवृक्षाः आरोपणीयाः इति आदेशं कृतवान्। कतिचन वर्षाणि व्यतीतानि, तस्मात् राज्यात् चर्मरोगः गतः, जनाः पुनः अपि स्वास्थ्यं प्राप्तवन्तः। एवमस्ति निम्बवृक्षस्य महत्त्वं। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।